विषयः तैत्तिरीयगतजयादिमन्त्राणां विवरणम्। प्रस्तोत प्राचार्यः सोति नागराजः बेङ्गलूरु। अत्र प्रतिपाद्यविषयाः मङ्गलाचरणम्, उपोद्घातः, वेदानां यज्ञार्थत्वं सामान्येन विव्रियते। तदनन्तरम् आपस्तम्भगृह्यसूत्रे जयादिविधायकसूत्रस्य अर्थः प्रस्तूयते। अनन्तरं जयाख्यमन्त्राणां विषये विवरणं दीयते। तत्र जयशब्दस्य सस्वरनिर्वचनं क्रियते। तत्र च आद्युदात्त अन्तोदात्तभेदाः विव्रियन्ते। तदनन्तरं चित्तं च चित्तिश्च इत्यनुवाके केचन विशेषाः प्रतिपाद्यन्ते। यथा तत्रत्य मन्त्रशैली, केषाञ्चन पदानां कालवाचित्वं, कुत्रचन उपलक्षणत्वम्, एवं विनियोगे च तत्र विशेषाः प्रस्तूयन्ते। तदनु अभ्यातानमन्त्राः, तेषाम् अनुषङ्गविषये विवरणं, तत्र च विशेषाः। प्रसङ्गात् श्रुत्यर्थनिर्णयप्रकारभेदाः प्रस्तूयन्ते। ऐन्द्रीन्यायादिकं प्रतिपाद्यते। अनन्तरं मन्त्रब्राह्मणयोः क्रमविपर्यासः, तत्र च चिन्ताक्रमः, हेतुफलक्रमः इत्यादि प्रस्तूयते। अनन्तरं स्वरसम्बन्धी विशेषः कश्चन प्रस्तूयते। यथा यच्छब्दयोगे अन्यथा च तिङन्तानां स्वरविषये यः भेदः सः विस्तरेण प्रतिपाद्यते। फलविचारे च विशेषः प्रस्तूयते। अनन्तरं तृतीयानुवाकार्थाः, तत्रत्य राष्ट्रभृन्मन्त्राः, येषु च रूपकालङ्कारप्रयोगः, केषुचित् पर्यायेषु भौतिकांशाः तत्रत्याश्च विव्रियन्ते। अन्ते अनुषङ्गविषयः प्रस्तूयते। तत्सम्बन्धी मीमांसाविचारश्च प्रस्तूयते। निगमने गृह्यकर्मणामपि विनियोगस्य समर्थनं क्रियते।